श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। एकं ब्रह्मैव द्वितीयं समस्तं सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशं कर्ता हर्ता त्वं हि सर्वस्य शम्भो नानारूपेषु एकरूपोऽपि अरूपः यद्वत् प्रत्यग्धर्म एकोऽपि अनेकः तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायाञ्च रौप्यं नीरैः पुरः तन्मृगाख्ये मरीचौ यद्वत् तद्वत् विश्वक् एषः प्रपञ्चः यस्मिन् ज्ञाते तं प्रपद्ये महेशं तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धः दुग्धमध्येऽपि सर्पिः यत्तच्छम्भो त्वं ततः त्वां प्रपद्ये शब्दं गृह्णासि अश्रवाः त्वं हि जिघ्रे अग्राणः त्वं यङ्घ्रिः आयसि दूरात् व्यक्षः पश्येत् त्वं रसज्ञोऽपि अजिह्वः कः त्वां सम्यक् वेत्ति अतः त्वां प्रपद्ये नो वेद त्वाम् ईश साक्षात् विवेद नो वा विष्णुः नो विधाताखिलस्य नो योगीन्द्राः नेन्द्रमुख्याश्च देवाः भक्तो वेद त्वाम् अतस्त्वां प्रपद्ये नो ते गात्रं नेशजन्मापि नाख्या नो वा रूपं नैव शीलं न तेजः इत्थं भूतोऽपि ईश्वरः त्वं त्रिलोक्या सर्वान् कामान् पूरयेः तद्भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशः त्वं च नग्नः अतिशान्तः त्वं वै वृद्धः त्वं युवा त्वं च बालः तत्त्वं यत्किं नासि अतः त्वां नतोऽहम्।